గురువాయిగూడెంలో ఓం శ్రీ సామియే శరణమయ్యప్ప. జంగారెడ్డిగూడెం మండలం గురువాయిగూడెంలో గ్రామంలో వేంచేసి ఉన్న శ్రీ హరిహర సుత అయ్యప్ప స్వామి వారి దేవస్థానంలో ఈ రోజు బుధవారం సందర్భంగా స్వామివారికి పంచామృత అభిషేకాలు జరిగినవి. భక్తులందరూ స్వామివారిని దర్శించుకున్నారు. కమిటీ సభ్యులు భక్తులకు తీర్థ ప్రసాదాలు అందజేశారు. नमो भवाय च रुद्राय च सर्वाय च पशुपते च नमो नमो प्रजनाय च नमो यान्याय क्षेम्याय च नमो ऊर्जाय गण्याय च सेनाय च धामकाय च नमो धामकाय स्थापनाय च संगाय च नमो पशुपते च मध्यामस्य सर्वगुणस्य वस्ति मे दुर्गच्छ मे चित्तं च मे विद्यं च मे वेद्यं च मे सुमुच्च मे ज्ञात्रं च मे सुमुच्च मे रसोश्च मे संविच्च मे ज्ञात्रं च मे समागश्च मे देवागश्च मे ज्येष्ठं च मे आदिमन्तं च मे मन्यश्च मे भामश्च मे व्योमश्च मे अम्भश्च मे महिमा च मे बलिमा च मे आदं च मे जनिष्यमां च मे शोकं च मे भविष्यच्च मे आदरोऽस्य भवात्मः ततो शासनाश्रयमे तस्मात् देवाद्यमतन्मदा वसन्तोश्चाहि दातुमुक्ता ग्रेष्मयुद्धशरद्भिः सप्तास्य।